श्री गणेशाय नमः। अथ नवग्रह स्तोत्रम् जपा कुसुम संकाशम् काश्यपेयम् महाद्युतिम् तमोरिम् सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम् दधि शंख तुषाराभम् क्षीरोदार्णव संभवम् नमामि शशिनं सोमं शंभोर्मुकुटभूषणं धरणी गर्भसंभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहं प्रियंगुकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुंडमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलांजनसमाभासं रविपुत्रं यमाग्रजं छायामार्तांडसंभूतं तं नमामि शनैश्चरं अर्धकायं महावीर्यं चंद्रादित्यविमर्दनं सिंहिकागर्भसंभूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसंकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषां आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूतेन संशयः। इति श्रीव्यासविरचितं नवग्रहस्तोत्रं सम्पूर्णम्।